श्री सरबेश्वरर कवचं भैरव उवाच प्रवक्ष्यामि शृणु देवेशि सर्वलक्षणमद्भुतं सरभं कवचं नाम्ना चतुर्वर्गबलप्रदं सरभः सालुवः पक्षिराजाख्यकवचस्यतु सदाशिवऋषिः बृहतिसन्दः सरबेश्वरदेवता प्रणवं बीजं बृहतिशक्तिः चतुर्वर्गार्थ सिद्ध्यर्थे विनियोगः कर अङ्गन्यासः ध्यानं रत्नानं सुप्रसन्नं तिरिनयनम् अमृतोन्मत्तपाशाभिरामं कारुण्यां बोधिमीशं वरदमभयदं चन्द्ररोगावदंसं सङ्गध्वन्या किलासा प्रीतिहतनितिना पासमानात्मदेहं सर्वेशं चालुवेशं प्रणतभयहरं पक्षिराजं नमामि कवचं श्रीशिवः पुरतः पादु मायाबीजस्तु पृष्ठतः पिनाकी दक्षिणां पादु वां पादु महेश्वरः सिंहाग्रं पादु मे शम्भुः जटिलं पादु शङ्करः नश्वरो वदनं पादु भ्रुवोर्मध्यं पुरान्तः भ्रुवौ मादु ममस्तानु कबर्ति पादौ लोचने शिवो मेश्वरो द्रयोः पादु वागीश पादु लम्बिकां नासाबुडो वृक्षारूढो नास्करं वृषभध्वजः स्मरारि पादु मे दाल्वो ओषट्यो भक्तवत्सलः पादु मृत्युञ्जयो तन्दान् शिबुगं पादु भूधरः परमेश कपालौ मे तिरिगं पादु कपालभृत् कर्णौ पशुपतिः पादु शूली पादु हनु मम स्कन्धद्वयं हरः पादु दुर्जटी पादु मे भुजौ भुजसन्धि महादेवः ईशानो मे भ्रुर्परं सनदि मध्यं जगन्नाथः प्रकोष्ठे चन्दिरशेखरः मणिपन्दे त्रिनेत्रेम भीमः पादु क्रौ मम करपृष्ठौ मृडः पादु रुद्रोऽङ्गुष्ठद्वयोर्मम उमा सहाय दर्जन्यौ भर्गो मे पादु मध्यमे अनामिके करालस्य कालकण्ठः कनिष्ठिके गङ्गाधरोऽङ्गुली पर्वाणि अप्रमेयो नागनिमे वक्षः तत्पुरुषः पादु कक्षः दक्षध्वरान्तकः गुह्यं प्रजाकरः पादु कुशिपार्श्वे महाबलः सत्यो जाति कडिं पादु पृष्ठभागे च भैरवः मोहनो जगनं पादु कुदं पादु जितेन्द्रियः ऊरुयुग्मं भवः पादु जानुयुग्मं भवान्तकः हूङ्कारः पादु मे जङ्गे पट्कारो मम कुल्पगे वषट्कारः पादु पृष्ठौ वौषट्कारो ऋणोस्थले स्वाहा करोऽङ्गुलिपार्श्वे स्वदाकारोऽङ्गुलिर्मम द्विरदसन्धिसन्तो मे रोमकूपानि सिंभजितः ध्वंसपादु मनोवेहं बालाजित् रुधिरं मम पुष्टिदपादु मे मांसं मेदो मे स्वस्तिदोऽवतु सर्वात्मास्तिशयं पादु मज्जां मम जगदप्रभु शुक्लं वृत्तिका पादु बुद्धिं वाचा मदीश्वरः मूलाधारं भुजं पादु भगवान् सर्वेश्वरः स्वाधिष्ठानमजः पादु मणिपुरमजप्रियः अनाहतं चालुवेशा विसुत्तं जीवनायक सर्वज्ञानप्रदो देवो ललाडं मे सदाशिवः ब्रह्मरन्ध्रं महादेवो पक्षिराजो किलात्मवान् सर्वलोकवशीकारः पादु मां प्रवर्कजित् वज्रमुष्टिवरापीति हस्तकालाग्निसन्निभः विजयासहित पादु चन्द्रिकाकुं ममाग्निजित् शक्तियेल कापालासि हस्त सौदामिनी तरभुः जयायुधो महाभीमः पादु वैश्वानरीदिशं दण्डशीराब्धिमुचलं पाशाङ्कुशकराम्बुजः यबान्धगो जिदायुक्ते निशं पादु यमां दिशं
खड्गखेडाग्नि परशु हस्त सक्त विमर्दनः अपराजि दयायुक्तः स्वाव्यात् निरुतिं दिशं पाशाङ्कुश धनुर्बाण पाणिकोणाय दाग्रजः हरिद्रापो निसम्पादु दारुणीं दिशमात्मनः ध्वज गर्ग च लोदारि भुजैर्दुर्गायुधोर्कलः सण्ड वेग शिवपादु सततं मारुतिं दिशं यदाक्ष श्रग्वरा पीदिकराम्बोजः श्रियायुतः कनहाभो मह तेजः पादु कौबेरिकां दिशं त्रिशूलाहि कपालाग्निः दोस्तलो विद्यायुतः भस्मोद्धूलित सर्वाङ्गो दिशं पादु अपराजितां जपाश्रग पुस्तकां पोज कमण्डलुकाराम्बुजः ऊर्ध्वं पादु किरायुक्तः सर्वभूत हिते रतः संघचक्र गदापीदि हस्तः पद्मायुधोऽव्ययः नीलाञ्जन समो नीलः पातालं पात्व नारदम् अनुग्धा च दिशः पादु सालुवो नरसिंहजित् सरभ पादु संग्रामे युक्ते वैरी कुलान्तकः सर्वसौभाग्यद पादु जाग्रत् स्वप्न शुशुब्दिषुः सर्वसम्पद्भरदः पादु धनधान्यादिकं मम सन्तानदः सुधान् पादु बौद्रानायुष्यकोनिसं बन्धून् वृत्तिकरः पादु गृहं मम वसङ्करः ग्रामं ग्रामेश्वरः पादु राज्यं पादु दिगम्बरः राष्ट्रं शान्तिकरः पादु राजानं धर्मसङ्ग्रहः मार्गं दुष्टहरः पादु धर्मकर्माणि भैरवः वडुः पादु मे सर्वं सज्य वस्ताभयेत् शुचः स्पर्शभीषण संसलिष्ट प्राणरक्षमं नोजवः पादालमूर्ति पावच्च प्रसादात् सासु सिद्धिकृत् साधक प्रणवं दारं नमो भगवते पिश प्रदिनाम चतुर्थ्यन्तं स्पृश इत्यभिधीयते नमो भगवते सरभाय ज्वल ज्वल प्रज्वल प्रज्वल सात्यं साधय साधय रक्ष रक्ष सर्व भूतभ्यो हुं भट् स्वाहा द्विज्वल प्रज्वल सात्यं साधय द्वित्वरश तत् सर्वभूतभ्यो हुं भट् स्वाहा तम्बत्र दीक्षणां स्पृश्य नश्यन् जपं कृत्वा प्रतिष्ठानं समाजितः प्रार्थयेत् अखिलं स्वेष्टं हृदिस्थं चालुवेश्वरं ये क्रामकादकाः क्रूराः कपडा दंष्टरकापडाः तस्कराः शत्रवः कृताः वधूसक्तविलोचनाः सत्मासारा विडा पृष्ठा दिवाचर निशाचराः ते सर्वे पक्षिराजस्य पक्षवादपराहताः स्त्रीबालसहिताः सिप्रं पितृमातृकालन्विताः बहसिक्ता हदस्थानाः यान्तु देशान्तरं स्वयं ये सदुष्टक्र हारक्षः पिशाचा दैवयोगतः चतुष्षष्टिगणाः सर्वे सप्रत्युत्तरिकाग्रह अष्टाशीतिमहाभूताः सप्तकोटिमहाग्रहाः नवदिज्वरभेदाश्च चत्वारिंशत् शिवाह्वयाः द्वात्रिंशत्वह्निवक्त्राश्च विंशमार्जारवक्त्रकः ते सर्वे सालुवे सस्य सङ्गनिस्वनमोहिताः विषण्णाः संवलिताः स्वान्ताः परप्राणपरायणाः कच्छन्तु सुप्रयोक्तारो देशान्तरमधुन्या येष मूषक बैलाल सुनका अपिल रुचिकाः आसीविष शिवव्याळि व्याघ्ररूपेक्ष सुगराः कृत्रास्येना काकाः काकाः तंसका भ्रंसका मृगाः एते सरव
हस्ताग्र नकोत्कीर विमोषकाः प्रभक्त्रच्च दासग्धा शिलादलनि पीडिताः संपेद दानवः शीघ्रं नश्यन्त्वकिल दुच्चराः नदं चक्युरहाः ग्वापिनादिवादो भविजतु न दहत् वसहे वह्निरायान्द्वावो न साधिकं न वर्षत्वदि वृष्टिश्च न बदत्व शनिः कवचित् न ग्रामद्भवं रुद्युच्च मास्त्वत्पादं कदाचनः नृयन्तांपसि जनाः नभवत्य शुभ क्वचित् नवतन्त्व शुभं वाक्यं जन्तवो मम देशके नादि वैरं तु जन्तूनाम् अन्योन्यं मम राज्यके भवन्तु सुखिनः सर्वे सर्वाः सन्तु पतिव्रताः सर्वाः सुयन्तु सत्पुत्रान् पौत्रान् च शुभलक्षणान् सर्वे वेदाश्च नन्दन्तु सर्वकल्याणकारणाः राज्यं क्षत्रवशं सास्तु राजा भवतु धार्मिक स्मश्रवन्तु भयोकावः बलन्तु ओषधयोदिकं भवन्तु भवदा वृक्षरुद्धिर्भवतु मे किल ममास्तु दरसा नूनम् आत्मज्ञानं सञ्चला कामक्रोधौ मोहलोभौ सम्मोहमदमत्सराः मास्तु मे क्वापि सर्वेश भगवन् करुणानिधे सर्वेश्वर विश्वेश पक्षिराज दयानिधे देहि मे निश्चलां भक्तिं प्रणतोऽस्मि पुनः पुनः गौरी वल्लभ कामेरे कालकूट विषादन मामुत्तरदायं पोदे त्रिपुरनान्तकारकः सालुवेश जगन्नाथ विश्वरक्षपरायण रक्ष मूषक गौरेभ्यो धान्य राशिमिमां प्रभो पक्षिराज महादेव प्रणदार्ति विनाशन मदीयानि पदार्थानि नित्यं पालय पालय सर्वज्ञेय सर्वलोकेश सर्वदुष्टविनाशकः तङ्गरेण हृदं वस्तुतत्त्वं तापय तापय ये मर्मवादिनः क्षुब्धरा चित्रो भद्रवकारकाः सर्वाचारा परित्यक्ता मानहीना च रोदहाः ते सर्वे सालुवे सस्य मुसलायुधैर्नीताः नश्यन्ति निमिषार्धेन भावकावृतधूलवत् ये जनत्रोषिणो हास्यास्ध्वनालोचितभूषणः सत्कर्म विघ्नकर्तारो शान्तवर्धसा वरानराः ये चालुवेशे हस्ताब्ज खड्गनिर्भिन्नदेहिनः वदन्तु भूतले यां यं प्राणास्तेषां प्रयात्वलं ददङ्घ्रिध्याननिर्धक्कपापकोशाय मन्त्रिणे मह्यं गृह्यन्ति ये तेषां विभवानि क्षयं कुरु द्वदाचार परं भक्तं साधकं मां विवेकिनं ये आक्रमन्ति सङ्ग्रामे ते सच्छन्तु वराहता द्वदीये नैव मार्गेण सङ्ग्रन्दमनादुरं ये वदन्ति परिवादं प्राताशीकिरं भवन्तु ते द्वद्दासं भयपीडं देये मां दर्शयितुं बलात् मनसामेन मन्यन्ते दत्स्वान्तं परमदूषणात् मनना कर्मणा ये तु कुर्वन्ति अतिशदुस्सहं ते महारोगशोकान्ताः वदन्तु आशु शिवाग्नेया मदीयानि पदार्थानि गृहीतुं योऽवलोकते दक्षिणादेव नष्टा सम्भवत् वास्वीश्वराज्ञया मदीयद्रव्यमाहृत्य ये गच्छन्ति हिदङ्कराः सिंहारिपाशसम्बद्धास्ते वरन्तु प्रदक्षिणा
समादीदाच ये सौराः गृहीतद्रव्यसञ्चयाः अवसावयवास्देः कच्छन्द्वत्य शिवाग्नेया तस्करा निम्नासपीताः स्वान्ताकृष्टधनादिकाः पक्षिराजाङ्कुशाकृष्टा समाह सन्तु ते हृतं ह समाहृत पदार्थाये देशादिदाचदङ्गराः सरवेश हलाकृष्टा ते आगच्छन्तु सानुकाः सौराग्रहीतुमुद्युक्ताः समागच्छन्तु मदगृहेह देशालुवेश पक्षभ्यां हदासक्सन्तु सत्वरं शान्तं विवेकिनं भक्तं द्वदङ्घ्रिध्यानतत्परं ह वरजन्तु ते सह प्राणाः शुभां यान्तु यमां पुरीं षड्दिरिं षट्कोष्ठहेयं तु रेगा येलाग्रसात्यके स्वेच्छामन्दिरं लिखित्वादु जपेनाराध्य साधकः उदङ्मुखः सहस्रन्तु रक्षणया जपेत् निशि अनिष्टाहरणे पञ्चरात्रं पश्चिमतिङ्मुखः इति गुह्यं महायन्त्रं परमं सर्वसिद्धिदं सरवे साख्यकवचं चतुर्वाहफलप्रदं प्रत्यहं प्रतिपक्षं वा प्रतिमासमदापि वा यो जपेत् प्रतिवर्षं वा वरेण्यं स शिवो भवेत्। एवं हि जपतः पुंसः पादकं सोपपदेहं सर्वं विलयमाप्नोति रविना तिमिरं यदा दशाब्दं यो जपेत् नित्यं प्रातरुत्थाय साधकः सर्वसिद्धिं समाश्रित्य देहान्ते स शिवो भवेत्। त्रिकालस्नानपूर्वं तु जनेत् द्वादशवार्षिकं कायेन नानेन यो देवी जीवन् मुक्ते भवेत्तु सः शतवारं जपेत् नित्यं मण्डलं यो वरानने सोनिमादिगुणान् प्राप्य विश्रेत् स्वेच्छया पुनः अतलादिधरण्यादिभुवनेषु चतुर्दश विसरेत् कामदः सर्वैः पूज्यमानो यदा सुखं त्रिमासं यो जपेत् नित्यम् अष्टोत्तरसहस्रकं सहसा सरभेशस्य सारुह्यं लभतेऽम्बिके षण्मासं यो देवं प्रयतस्तु दृढव्रतः मन्त्रोपधारकैर्मन्त्रैः सह सिद्धिप्रदायकैः मम लोके स सम्पूज्यो विष्णुलोके तथैव च ब्रह्मलोके च रमते सर्वत्र न निवर्तते इन्द्राग्नियमराक्षसजलेश भवनैः सहः सोमेश रुद्रलक्ष्मीशैः दिशां बाह्यैः स पूज्यते आदित्य सोम पृथ्वीज बुध श्री गुरु भार्गवैः पूज्यते सक्रहैः सर्वैः शनि राहु सुकेतुभिः कृत्वाङ्गिरपुलस्तस्यै च पुलहात्रिमरीचिभिः दक्ष कश्यप भृग्वब्ज योनिभिः सह पूज्यकेः भैरवैर्वसुपिरुत्सुरादित्यैर्बालकिल्यकै दिग्गजैः च महानागैः दिव्यास्त्रैर्दिव्यवाहनैः सूरिद्भिः साकरैः सकलैर्देवतामिच्च साधनैः दानवैः राक्षसैः क्रूरैः सिद्धगन्धर्वकिन्नरैः यक्षविद्याधरैर्नागैः अप्सरोभिः सपूज्यते अपस्मारगृहैर्भीमैः उन्मत्तैः राक्षसैः ग्रहैः वेदालैः केसरैः मन्द्रैः कुक्ष्माण्डैः ब्रह्मराक्षसैः ज्वालावक्त्रैस्तमोहारैः स्त्रीग्रहैः पापविक्रमैः भूतप्रेतपिशाचाद्यैः ग्रहैः सर्वैः स पूज्यते। किमत्र बहुनोक्तेन तव भक्ष्यं यदा ददाह मायस विष्णुना सैव विश्वकर्त्रा च बाल्यते
भवत्या च महालक्ष्म्या ब्रह्मण्यात्यष्ट मातृभिः गणेश्वराति योगीन्द्रैः योगिनीभिः स पाल्यते य इदं प्रजपेत् नित्यं त्रिकालध्यानपूर्वकं सर्वसिद्धिमवाप्नोति सहसा साधकोत्तमः। देवदेव महादेव शिवकारुण्यवारिते पाहि मां प्रणतं स्वामिन् प्रसीद सततं मम। यत्कृत्यं तन्न कृतं यत्कृत्यं कृत्यवत् ददाचरितम् उभयोः प्रायश्चित्तं शिव तव नामाक्षरद्वयोच्चरितम् इति आकाशभैरवतन्त्रे सरभेश कवचं नाम सम्पूर्णम्।